अदध्यानं महा ओम कालाव्राव्रां कटाक्षरकुलभयदां मौलिबन्धेन्दुरेखां संघं चक्रं कृपाणं त्रिशकमपि करे रोद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्याये दुर्गाजयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामे ओम भूर्भुवः श्री महालक्ष्मी दिव्ये नमः श्री लडियाल दिव्ये नमः। ओम ऋषिरुवाच सत्रादय सुरगणा निहते दिवीरे तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टवो प्रणतिनं रसिरोदरा सा वाग्भिप्रासपुलकोद्गमचारुदे देव्या यया तत्विदं जगदात्मशक्त्या निशेषदेवगणशक्ति समूहमूर्त्या तामम्बिकामखिलदेव महशिभोजा भक्त्यानतास्मविदधातु शुभानिशान् यस्या प्रभावमतुलं भगवानन्दो ब्रह्माहरचनैव कमलं बलं च सा चण्डिका किल जगत्परिपालनाय नासाय च शुभभयस्य मतिं करोतु या श्री स्वयं सुगतिनां भवने स्वलक्ष्मी पापात्मनां कृतधियां हृदये सुबुद्धि श्रद्धां सतां कुलजना प्रभवस्य लज्जा त्वां ताम्रता स्म परिपालय देवि विश्वं किं वर्णयाम तव रूपमचिन्तमेत किं चातिवीर्यमसुरक्षयकार्यभूरि किं चाहवे सुचरितानि तवाद्भुतानि सर्वेषु देवसुरदेव गणाधिकेषु हेतो समस्त जगतां त्रिगुणापितोषे न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूताम् मभ्याकृता हि परमा प्रकृतिस्त्वमाद्य यस्या समस्तसुरता समुदीरणेन तृप्तिप्रियादि सकलेषु मखेषु देवी स्वाहा शिवे पेत्रगण स च तृप्तिहेतु रोचारसे त्वमत एव जने स्वदान् या मुक्तिहेतुर्विचिन्त्य महाव्रता त्वम् अभ्याससे सुनियतेन्द्रियतत्वसार मोक्षात् विद्याशिषा भगवती परमा हि देवी शब्दात्मिका सुमलार्यजुषां निधान मुदगीतराम्य पदपाठपतां च सानं देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन् मेधासि देवी विदिता किल सात्रसारा दुर्गासि दुर्गभवसागर नौरसंगा श्रीकीटवारिहतये कृताधिवासा गारी त्वमेव शशिमूलकृता प्रतिष्ठा ईशसहसममलं परिपूर्णचन्द्रबिम्बानुगारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं बृहत्तमातरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं प्रकुटे कराला मोद्यांशुशाकद्रष्टा च वियन्न सद्या प्राणान् मुमोच महिषास्तदतीव चित्रम् कीर्जिप्यते हितोपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलाने विज्ञातमेतदनैव यदस्तमेतन् नीतं बलं सुविपुलं महिषासुरस्याति सम्मता जनपदेषु धनानि तेषां तेषां यशासि न च सीदति धर्मवर्गा धन्यास्त एव निवृतात्मज प्रत्यधारा येषां सदाभ्युदयदा भवति प्रसन्न धर्म्याणि देवी सकलानि सदैव कर्म नित्यादता प्रतिदिनं सुकृति करोति स्वर्गप्रियाति च ततो भवति प्रसादा लोकात्रयेऽपि फलदा ननु देवि तेन दुर्गे स्मृता हर्षि भीतिमशेषजन्तो स्वस्ते स्मृता मतिमतीव शुभं ददासि दारिद्र्य दुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदा दचित् एभिर्हते जगदुपेति सुखं ददेते कुर्वन्तु नाम नरकाय चिराय पापं संग्राममृत्युमधिगम्य दिवं प्रयान्तो मत्वेति नूनमैतान् विनिहंसि देवी दृष्टेव किं न भवति प्रकरोति भस्मा सर्वासुरा नरिषु यत् प्रहिणोषि सत् लोकान् प्रयान्तु रिपुवोऽपि हि सहस्रभूता इत्थं मतिर्भवति ते स्वपितेति साधे खड्गप्रभा निकरविस्फुरणे स्ततोऽग्रे शूलाग्रकान्त निवहेन दिशो सुराणा यत्नागता विलयमंसुमदिन्दुगण्ड
यो ज्ञाननं तव विलोकयतां तदेत् दुरव्रतव्रतशमनं तव देवि शीलं रूपं तदेतदविचिन्त्यमतुल्यवन्ये वीर्यं च हन्त्रः तदेव पराक्रमाण वैरीष्वपि प्रकटिते वदया त्वयेतं केनोपमा भवतु तेस्य पराक्रमास्य रूपं च शत्रुभयकारितिहारिकोत्रं चित्ते कृपा समरनिष्ठुरता च दृष्ट्वा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं दया समरमूर्धनितेऽपि हत्वा नीतादिवं रिपुगणाभयमाप्यपात मस्माकमुन्मदसुरारिभवं नमस्ते सुरेन पाहिनो देवी पाहि खड्गेन साम्बिके घण्टासुरन् पाहि चाभुज्यानि सुरेन सा प्राचां रक्षपति च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मसुरस्य उत्तरस्यां तदेश्वरे सौम्यानि यानि रूपाणि त्रैलोक्ये विसरन्ति ते यानि चादृतगौराणि ते रक्ष्मास्तदा भुवन् खड्गशूलगदादीनि यानि चास्तां तेऽम्बिके करपल्लवसङ्गीनि ते रस्मान् रक्ष सर्वतः ऋषिर्वाच एवं स्तासुरे दिव्ये कुसुमे नन्दनोद्भवे अर्चितां जगदादाते तथा गन्धानुलेपने भक्त्या समितदिस्ते दिव्ये धूपे धूपिता प्राप्सा सुमुखे समस्तान् प्रतां स्वरान् दिव्यवाच प्रियतां त्रिदशा सर्वे यदस्मतो विवाञ्छितं देवाच भगवत्या कृतं सर्वं न किञ्चित् अवशिष्यते यदि अन्यथा शत्रुरस्माकं महिषासुरा यदि चापि विरोधेय त्वयास्माकं महेश्वरे संस्मृता संस्मृतं नो हिंसेता परमापद यस्य मित्रेस्त्वे वित्त्वा तुष्यमुद्लाने तस्य वितर्भवे तन्दारादि सम्पदां वृद्धये स्मत्प्रसन्ना त्वं भवेतान् सर्वदाम्बिके इति ऋषिर्वाच इति प्रसादा देवे जगतोते तदात्मना तदेवतावत् काले भगवान्